सहस्रशी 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 रेखापुरुखः सहस्राक्षः सहस्राक्षः सहस्रपात सहस्रपात सभूमिगुं सभूमिगुं सर्वतस सर्वतस पृतवात्यतिष्ठ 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 दशाङ्गुलं दशाङ्गुलं पुरुख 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 एवेदग्गु एवेदग्गु सर्वंजन सर्वंजद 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 भूतंजच्च भूतंजच्च भाव्यं भाव्यं उताम्री उताम्री तत्वस्येषा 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 नो जदन्ये नो जदन्ये नातिरोहति नातिरोहति एतावानस्य एतावानस्य महिमातो महिमातो जायाश्च पुरुखः जायाश्च पुरुखः पादोस्य पादोस्य विषवा विषवा भूतानि भूतानि त्रिपादस्या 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 मृतं दिवि मृतं दिवि मृतं त्रिपादूर्ध्व त्रिपादूर्ध्व उदयित पुरुखः उदयित पुरुखः पादो पादो सेहाभवत् पुनः सेहाभवत् पुनः सेहाभवत् पुनः ततो
विखवं ततो विख वं विकरा मत्शासना नसने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यर्च्य तपश्चात् भूमिमथो पुरः तस्मादज्ञात् सर बहुतः संभृतं प्रीखदाजम् पशुस्ताश्चकरे वायव्या नारण्या ग्राम्याश्च जे तस्मादज्ञात् सर्वभूतरीचः सामानि जगनीरे छन्दागु सी जगनीरे तस्माद्यजुस्तस्मा दजायत तस्मादसवा
तस्मादसवा अजायन्त जे केचो भयादतः गावो हजग्निरे तस्मात् जाता अजावयः तं जगियं बर्हिखि प्रोक्षन् उरुखन् जातमगरतः तेन देवा अयजन्त साध्या ऋखयश्च जे जदपुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्या शीत किं बाहु किमुरुपादा उच्यते